श्रीमद्भागवत महापुराणं चतुर्थस्कन्धः अथ अष्टाविंशोऽध्यायः। நான்காவது ஸ்கந்தம் 28வது அத்தியாயம். புரஞ்சனன் பெண்ணாக பிறத்தல், அவிஜ்ஞாதனது உபதேசத்தால் முக்தி பெறுதல். நாரத உவாச்ச சைனிகாபயநாம்னோ யே பர்ஹிஷ்மந்திஷ்டகாரிணः प्रज्वारकालकन्याभ्यां विचेरुरवनीमिमां त एकदातुरभसा पुरञ्जनपुरीं नृप रुरुधुर्भौमभोगाढ्यां जरत्पन्नगपालितां कालकन्यापि बुभुजे पुरञ्जनपुरं बलात् ययाभिभूतः पुरुषः सद्यो निस्सारतामियात् तयोपभुज्यमानां वै यवनाः सर्वतो दिशं द्वारभिः प्रविश्य सुभृशं प्रार्थयन् सकलां पुरीं तस्यां प्रपीड्यमानायाम् अभिमानी पुरञ्जनः अवापोरुविदां स्तापान् कुटुम्बी ममताकुलः कन्योपगूढो नष्टश्रीः कृपणो विषयात्मकः नष्टप्रज्ञो हृदैश्वर्यो गन्धर्वयवनैर्बलात् विशीर्णां स्वपुरीं वीक्ष्य प्रतिकूलाननादृतान् पुत्रान् पौत्रानुगामात्यान् जायान् जगतसौहृदाम् आत्मानं कन्यया ग्रस्तं पञ्चालन् अरिदूषितान् दुरन्तचिन्ताम् आपन्नो न लेभे तत्प्रतिक्रियां कामान् अभिलषन् दीनो यातया मांशकन्यया विगतात्मगतिस्नेहः पुत्रदारांश्च लालयन् गन्धर्वयवनाक्रान्तां कालकन्योपमर्तितां हातुं प्रचक्रमे राजा तां पुरीमनिकामतः भयनाम्नोऽग्रजो भ्राता प्रज्वारः प्रत्युपस्थितः ददाह तां पुरीं कृत्स्नां भ्रातुः प्रियचिकीर्षया तस्यां सन्दह्यमानायां सपौरः सपरिच्छदः कौटुम्बिकः कुटुम्बिन्या उपातप्यत सान्वयः यवनोपरुद्धाय तनोग्रस्तायां कालकन्यया पुर्यां प्रज्वारसंसृष्टः पुरपालोन्वतप्यत न शेके सोवितुं तत्र पुरुकृच्छ्रोरुवेपतुः गन्तुम् ऐच्छत् ततो वृक्षकोटरादिवसानलात् शिथिलावयवो यर्हि गन्धर्वैर्हृतपौरुषः यवनैररिभिराजन्नुपरुद्धोरुरोधः दुहितृः पुत्रपौत्रांश्च जामिजामातृपार्षदान् स्वत्वावशिष्टं यत्किञ्चित् गृहकोशपरिच्छदम् अहं ममेति स्वीकृत्य गृहेषु कुमतिर्गृही दध्यौ प्रमदया दीनो विप्रयोग उपस्थिते लोकान्तरं गतवती मय्यनाथा कुटुम्बिनी वर्तिष्यते कथं त्वेषा बालकान् अनुशोचति न मय्यनाशिते भुङ्क्ते नास्नाते स्नाति मत्परा मयि रुष्टे सुसन्त्रस्ता भत्सिते यत वाग्भयात् प्रबोधयति मा विज्ञं व्युषिते शोककर्षिता वत्मैदद्गृहमेधीयं वीरसूरपि नेष्यति कथं नु दारकादीना दारकीर्वा परायणाः वर्तिष्यन्ते मयि गते भिन्ननावैवो दधौ एवं कृपणया बुद्ध्या शोचन्तं मददर्हणं रहितुं कृतधीरेणं भयनामाभ्यपद्यत
पशुवद्यवनैरेष नीयमानस्वकंशयम् अन्वद्रवन्ननुपथाः शोचन्तो वृषमातुराः पुरीं विहायोपगत उपरुद्धो भुजङ्गमः यदा तमेवानुपुरी विशीर्णा प्रकृतिं गता विकृष्यमानः प्रसभं यवनेन बलीयसा नाविन्दत्तमसाविष्ठः सखायं सुहृदं पुरः तं यज्ञपशवोनेन संज्ञप्ता ये दयाळुना कुठारैश्चिच्युदुक्रुद्धाः स्मरन्तोमीवमस्य तत् अनन्तपारे तमसि मग्नो नष्टस्मृतिः समाः शाश्वतीरनुभूयार्तिं प्रमदासङ्गदूषितः तामेव मनसा गृह्णन् बभूव प्रमदोत्तमा अनन्तरं विदर्भस्य राजसिंहस्य वेश्मनि उपयेमे वीर्यपनां वैदर्भीमलयध्वजः युधि निर्जित्य राजन्यान् पाण्ड्यः परपुरञ्जयः तस्यां स जनयाञ्चक्र आत्मजामसितेक्षणां यवीयसः सप्तसुतान् सप्तद्रविडभूभृतः एकैकस्या भवत्तेषां राजन् अर्बुदमर्बुदं पोक्ष्यते यद्वंशधरैर्महीमन्वन्तरं परम् अगस्त्यः प्राग्दुहितरम् उपयेमे धृतव्रतां यस्यां दृढच्युतो जात इद्मवाहात्मजो मुनिः यतनयेभ्यक्ष्मां राजर्षिर्मलयध्वजः आरिराधयिषुः कृष्णं स जगामकुलाचलं हित्वा गृहान् सुतान् भोगान् वैदर्भीमदिरेक्षणा अन्वदावत पाण्ड्येशं ज्योत्स्नेव रजनीकरं तत्र चन्द्रवसा नाम ताम्रपर्णीवटोदका तत्पुण्यसलिलैर्नित्यम् उभयत्रात्मनो मृजन् गन्धाष्टिभिर्मूलफलैः पुष्पपर्णैस्तृणोदकैः वर्तमानः शनैर्गात्रकर्शनं तप आस्थितः शीतोष्णवातवर्षाणि क्षुत्पिपासे प्रिया प्रिये सुखदुःखे इति द्वन्द्वान् यजयत्समदर्शनः तपसा विद्यया पक्वकषायो नियमैर्यमैः युयुजे ब्रह्मण्यात्मानं विजिताक्षानिलाशयः आस्ते स्थाणुरिवैकत्र दिव्यं वर्षशतं स्थिरः वासुदेवे भगवती नान्यद्वेदोत्वहन् रतिं सव्यापकतयात्मानं व्यतिरिक्ततयात्मनि विद्वान् स्वप्न इमामर्ष साक्षिणं विररामः साक्षात् भगवतोक्तेन गुरुणा हरिणा नृप विशुद्धज्ञानदीपेन स्फुरता विश्वतोमुखं परे ब्रह्मणि चात्मानं परं ब्रह्म ततात्मनि वीक्षमानो विहायेक्षाम् अस्मात् उपररामः पतिं परमधर्मज्ञं वैदर्भीमलयध्वजं प्रेम्णा पर्यचरद्दित्वा भोगान् सा पतिदेवता चिरवासा व्रतक्षामा वेणीभूतशिरोरुहा बभावुपपतिं शान्ता शिखा शान्तमिवानलम् अजानति प्रियतमं यदोपरदमङ्गना सुस्थिरासनमासाद्य यथा पूर्वमुपाचरत्
यदा नोपलभ्येदाङ्घ्रायुष्मानं पत्युरर्चति आसीत् संविघ्नहृदया युतभ्रष्टा मृगीयता आत्मानं शोचति दीनम् अबन्धुं विक्लवाश्रुभिः स्तनवासिच्य विपिने सुस्वरं प्ररुरोदसा उत्तिष्ठोत्तिष्ठ राजर्षे इमां मुदति मेखलां दस्युभ्यः शत्रुबन्धुभ्यो बिप्यतिं पातुमर्हसि एवं विलपति बाला विपिनेऽनुगता पतिं पतिता पादयोर्भर्तुः रुदत्यश्रून्यवर्तयत् क्षितिं दारुमयीं चित्वा तस्यां पत्युः कलेवरम् आदीप्य चानुमरणे विलपन्ती मनोदधे तत्र पूर्वतरः कश्चित् सखा ब्राह्मण आत्मवान् सान्त्वयन् वल्गुना साम्ना तामाह रुदतीं प्रभो ब्राह्मण उवाच का त्वं कस्यासि को वायं शयानो यस्य शोचसि जानासि किं सखायं मां येनाग्रे विचचत्थः अपि स्मरसि चात्मानम् अविज्ञातसखं सखे हित्वा मां पदमन्विच्छन् भौमभोगरतो गतः हंसावहं च त्वं चार्य सखायौ मानसायनौ अभुताम् अन्तरावौकः सहस्रपरिवत्सरान् सत्वं विहाय मां बन्धो गतो ग्राम्यमतिर्महीं विचरन् पदमद्राक्षीः कयाचिन्निर्मितं स्त्रिया पञ्चारामं नवद्वारम् एकपालं त्रिकोष्ठकं षट्कुलं पञ्चविपनं पञ्चप्रकृतिस्त्रीदवं पञ्चेन्द्रियार्था आरामा द्वारः प्राणा नवप्रभो तेजोपन्नानि कोष्ठानि कुलमिन्द्रियसङ्ग्रहः विपनस्तु क्रियाशक्तिर्भूतप्रकृतिरव्यया शक्त्यधीशः पुमांस्त्वत्र प्रविष्टो नावबुध्यते तस्मिन् स्त्वं रामया स्पृष्टो रममानो श्रुतस्मृतिः तत्सङ्गादिदृशीं प्राप्तो दशां पापीयसीं प्रभो न त्वं विदर्पदुहिता नायं वीरः सुहृत्तव न पतेस्त्वं पुरञ्जन्या रुद्धो नवमुखे यया माया ह्येषा मया सृष्टा यत्पुमांसं स्त्रियं सतीं मन्यसे नो भयं यद्वै हंसौ पश्यावयोर्गतिम् अहं भवान् न चान्यस्त्वं त्वमेवाहं विचक्ष्व भोः ननौ पश्यन्ति कवयश्चित्रं जातुमनागपि यथा पुरुष आत्मानम् एकमादर्श चक्षुषोः विताभूतम् अवेक्षेत तथैवान्तरमावयोः एवं समानसोऽहंसेन प्रतिबोधितः स्वस्तस्तद्व्यभिचारेण नष्टामाप पुनस्मृतिं बर्हिष्मन्नेददत्यात्मं पारोक्ष्येन प्रदर्शितम् यत्परोक्षप्रियो देवो भगवान् विश्वभावनः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे पुरञ्जनोपाख्याने 28ोऽध्यायः। हरे नमः हरे नमः हरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।